नमः। ॐ महाभूताय नमः। ॐ महानिधये नमः। ॐ कुमुदाय नमः। ॐ कुन्दराय नमः। ॐ कुन्दाय नमः। ॐ पर्जन्याय नमः। ॐ पावनाय नमः। ॐ अनिळाय नमः। ॐ अमृतासाय नमः। ॐ अमृतवपुषे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वतोमुखाय नमः। ॐ सुलभाय नमः। ॐ सुव्रताय नमः। ॐ सिद्धाय नमः। ॐ शत्रुजिते नमः। ॐ शत्रुतापनाय नमः। ॐ न्यग्रोधाय नमः। ॐ उदुम्बराय नमः। ॐ अश्वत्थाय नमः। ॐ चाणुरन्ध्रनिषूदनाय नमः। ॐ सहस्रार्चिषे नमः। ॐ सप्तजिह्वाय नमः। ॐ सप्तेधसे नमः। ॐ सप्तवाहनाय नमः। ॐ अमूर्तये नमः। ॐ अनघाय नमः। ॐ अचिन्त्याय नमः। ॐ भयकृते नमः। ॐ भयनाशनाय नमः। ॐ अणवे नमः। ॐ बृहत्ते नमः। ॐ कृशाय नमः। ॐ स्थूलाय नमः। ॐ गुणभृते नमः। ॐ निर्गुणाय नमः। ॐ महत्ते नमः। ॐ अधृताय नमः। ॐ स्वधृताय नमः। ॐ स्वास्याय नमः। ॐ प्राग्वंशाय नमः। ॐ वंशवर्धनाय नमः। ॐ भारभृते नमः। ॐ कथिताय नमः। ॐ जोगिने नमः। ॐ जोगिशाय नमः। ॐ सर्वकामदाय नमः। ॐ आश्रमाय नमः। ॐ श्रमणाय नमः। ॐ क्षमाय नमः। ॐ सुपर्णाय नमः। ॐ वायुवाहनाय नमः। ॐ धनुर्धराय नमः। ॐ धनुर्वेदाय नमः। ॐ दण्डाय नमः। ॐ दमयित्रे नमः। ॐ दमाय नमः। ॐ अपराजिताय नमः। ॐ सर्वसहाय नमः। ॐ नियन्त्रे नमः। ॐ अनियमाय नमः। ॐ अयमाय नमः। ॐ सत्त्ववते नमः। ॐ सात्विकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ अभिप्रायाय नमः। ॐ प्रियार्हाय नमः। ॐ अर्हाय नमः। ॐ प्रियकृते नमः। ॐ अदहं विरोचनाय नमः। ॐ अनिर्भिन्नाय नमः। ॐ सूर्याय नमः। ॐ प्रीतिवर्धनाय नमः। ॐ विहाय सगतये नमः। ॐ ज्योतिषे नमः। ॐ सुरुचये नमः।